पादानां भूमिरेवावलम्बनं त्वयि जाता परदानां त्वमेव शरणं शिवे। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वाम् आराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिन् सञ्चिन्वन् विरचयति लोकान् विकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरसंशुद्ध्यैनं भजति वसितो धूलन वीधिम्। अविद्यानाम् अन्तस्तिमिरमिहिर द्वीपनगरी जडानां चैतन्यस्तबकमकरन्द श्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्य अभिनया। भयात्रातुं दातुं फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वाम् आराध्यां प्रणतजनसौभाग्यजननी पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महताम्। धनुपौष्पं मौर्वीं मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः तदप्येका सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गते लब्ध्वा जगदिदमनङ्गो विजयते। कर्णकाञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणता शरश्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि ददाना करतलै
కతి జనచితానంద లహరీ త్వయా హృత్వా వామం వపుర పరితృప్తేన మనసా శరీరార్థం శంభో అపరమపి శంకే ऋतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडाल मकुटं ధన్యవాదాలండి. ఈ అవకాశం నాకు ఇచ్చినందుకు, ఇలాంటి పెద్దలందరి ముందర పాడే అవకాశం దొరికినందుకు ఆ భగవంతునికి శతకోటి వందనాలు. ధన్యవాదాలు.